इदानीं व्याकरणदृष्ट्या किञ्चित् पश्यामः। व्याकरणे यदा पदनिर्माणं भवति तदर्थं पाणिनिः एकक्रमस्य अनुसरणं करोति। भाषामध्ये एवं भवति, एक मूलपदं भवति, तत्र किमपि योजयामः, किं भवति, अन्य एकपदम् आगच्छति। यद् वयं योजयामः तस्य नाम प्रत्ययः इति। प्रत्ययः इति वदामः। प्रत्ययः नाम यत् वयं योजयामः, नाम पाणिनि वदति एतत् योजयतु इति। एवं सः यद्वदति तस्य एकनामकरणं कृतवान् प्रत्ययः इति। किमर्थं योजनीयम् इति तस्य उद्देश्यमपि वदति। एवं योजयति एवं भवति, रूपं भवति, एवम् अर्थः भवति, तदर्थम् एतत् योजयतु इति पाणिनिः उपदेशं करोति। प्रधानतया सुप् इति एकः प्रत्ययः अस्ति, सुप्रत्ययः इति वदामः। सुप्रत्ययं यदा योजयति तदा किं भवति इति चेत् विभक्तिरूपाणि सिद्ध्यन्ति। इदानीं रामः, रामो, रामाः, इदानीं प्रातस्मरणे वयम् उक्तवन्तः किल, कथं रामः, रामो, रामाः इति रूपम् आगच्छति इति चेत् राम इति मूलपदम् अस्ति। राम इति मूलपदं प्रातिपदिकम् इति वदामः। तत्र सुप् योजयति तदा रामः, रामो, रामाः इति रूपं सिद्ध्यति। अतः सुप् इति प्रत्ययः, सुप् इति प्रत्ययः अस्ति। सुप्रत्यययोजनेन किं भवति, विभक्तिरूपं सिद्ध्यति, रूपाणि सिद्ध्यन्ति। अतः विभक्तिरूपनिमित्तं सः किं योजयति अथवा योजयतु इति वदति, सुप् इति प्रत्ययं योजयतु। अतः सुप् इति प्रत्ययः। इदानीं राम, कृष्ण इत्यादिकं वदामः किल, हरि, एतत् सर्वं क्रियापदं वा नामपदं वा? अतः सुप्पु कुत्र योजयामः, क्रियापदे वा नामपदे वा? नामपदे। नामपदे सुप्पु योजयति तस्य पदस्य विभक्तिरूपाणि भवन्ति। अतः सुप्रत्ययः। तिङ् इति प्रत्ययः अस्ति इति। तिङ् इति प्रत्ययः। इदानीं पठति, पठतः, पठन्ति इति वयं वदामः किल, नामपदं वा क्रियापदं वा? क्रियापदं। तत्र अन्तिमे किम् आगच्छति, ति इति आगच्छति किल। क्रियापदस्य मूलपदं तस्य नाम धातुः, नामपदस्य मूलपदमस्ति किल, तस्य नाम प्रातिपदिकम्। प्रातिपदिकेन सुप् योजयति विभक्तिरूपाणि भवन्ति। धातुः अस्ति किल, धातुना सह तिङ् योजयति, क्रियारूपाणि सिद्ध्यन्ति, क्रियारूपाणि सिद्ध्यन्ति। अतः सुप्रत्ययः अनन्तरं तिङ् इति प्रत्ययः अस्ति। सुप् तिङ् इति एतत् आङ्ग्लभाषायाम् अब्रिवियेशन् इति वदामः किल, संस्कृते प्रत्याहारः इति वदामः। सुप् इति प्रत्याहारः अस्ति। सु औजस् इति सः वदति, आरम्भे सु इति अस्ति, अन्तिमे इप् इति अन्तिमे अस्ति, अतः योजयित्वा सः सुप् इति। कथम्
अब्रिवियेशन् करणीयम् इति उक्तवान् अस्ति आदिरन्तेन सहेत इति एकसूत्रमस्ति सुप् इति सु इति आदि अस्ति अन्ते इत् भवेत् इप् इति इत् अतः योजयति चेत् आरम्भतः अन्तिमपर्यन्तं यदस्ति तत्सर्वम् इति स्वीकरोतु इति सामान्यम् अब्रिवियेशन् उपयुज्य एव वयं व्यवहारं कुर्मः दूरदर्शन् इति वदामः वा न DD इति वदामः किल ब्याङ्क् गत्वा किं वदति डिमाण्ड् ड्राफ्ट् इति न वदामः DD इति वदामः किल अतः व्यवहारे सरलम् इति कारणेन वयम् अब्रिवियेशन् उपयुज्य एव कुर्मः किन्तु अब्रिवियेशन् कथं कुर्मः पदद्वयमस्ति चेत् प्रथमपदस्य प्रथमाक्षरं द्वितीयपदस्य प्रथमाक्षरम् इति सामान्य व्यवहार मध्ये अस्ति किन्तु शास्त्रे कथं करणीयम् इति पाणिनि मार्गदर्शनं कृतवान् तदेव सिस्टम् इति वदामः किल तत् सिस्टम् सः आनीतवान् अब्रिवियेशन् सिस्टम् आनीतवान् अतः अत्र सुप् इति प्रत्ययः अस्ति किल तत् सुप् इति किमस्ति प्रत्ययः अस्ति सुप् इति दीर्घं वा केवलं सुप् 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 इति योजयामः वा प्रत्याहारः अस्ति सुप् इति प्रत्याहारः सुप् इति प्रत्याहारः एवमेव तिङ् इति प्रत्याहारः अस्ति किन्तु तिङ् इति प्रत्ययः कुत्र योजयामः क्रियापदेन धातुना सह योजयामः क्रियापदं नाम अत्र धातुः नाम क्रियापदस्य मूलपदमस्ति तत्र तिङ् इति योजयति तदा किं भवति क्रियारूपाणि भवन्ति सामान्यं वयं किं वदामः लकाराः इति वदामः लट् लकारः लङ् लकारः इति सर्वत्र ला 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 इति आगच्छति अतः स्मरणार्थं सौकर्यम् इति कारणेन पाणिनि किं कृतवान् लकाराः इति कति लकाराः सन्ति 10 लकाराः सन्ति अतः 10 लकाराणां रूपाणि सिद्ध्यन्ति कथं धातु अस्ति तत्र वयं तिङ् योजयामः तथा 10 लकाराणां रूपाणि सिद्ध्यन्ति अतः सुप्रत्ययः तिङ् प्रत्ययः इति प्रधानतया द्वयमस्ति पुनः अन्य प्रत्ययद्वयमस्ति एकं तु कृत् प्रत्ययः कृत् इति प्रत्ययः अस्ति कृत् प्रत्ययस्य विशेषः कः सामान्यं यदा दीपावली वा अन्य एक उत्सवः आगच्छति वयं किं कुर्मः नूतनवस्त्रं धरामः नूतनवस्त्रस्य मार्गद्वयमस्ति एकं तु केवलं क्लात् स्वीकुर्मः अनन्तरं तत्र गत्वा सीवनं कृत्वा धरामः एकः मार्गः अनन्तरम् अन्य एकः मार्गः अस्ति साक्षात् आपणं गत्वा यत् स्टिच् कृतमस्ति तद् स्वीकुर्मः द्वयमपि रिसल्ट् पश्यामः द्वयमपि समानमेव किन्तु प्रक्रिया भिन्ना प्रासेसिङ्ग् भिन्नमस्ति किल अतः यदा प्रासेसिङ्ग् करोति इदानीं क्लात् स्वीकृत्य टैलर् समीपं दत्वा स्वीकृत्य तद् सामान्यम् अस्मिन् दीपावली मध्ये पूर्वं ददाति अग्रिमदीपावली पूर्वं सः ददाति अतः एवं किन्तु यदा रेडिमेड् इति चेत् स्वीकृत्य उपयोगं कर्तुं शक्नुमः एवमेव अत्र तिङ् इति अस्ति किल तिङ् तत्र प्रासेसिङ्ग् अस्ति अन्य किञ्चित् रेडिमेड् फार्म् आवश्यकं तदर्थम् एकव्यवस्थां कृतवान् पाणिनि तदेव कृत् प्रत्ययः इति कृत् इति यदा योजयति तदा तिङ् रूपेण यत् भवति तस्य फलं भवान् स्वीकर्तुं शक्नोति इति
उदाहरणार्थं वदामि, गच्छत् इति अस्ति, गच्छति इति वदामः किल, गच्छति अनन्तरं तस्य भूतकालः अगच्छत् इति वदामः। समान अर्थे नाम भूतकाल अर्थे गतवान् गतवती इति सम्भाषण सन्दर्भे वयम् उपयोगं कुर्मः किल। कालः कालः कः, राहुकालः न, कालः भूतकालः। अगच्छत् इति वदति भूतकालः एव, गतवान् गतवती इति वदति भूतकाल अर्थः अस्ति, किन्तु तद् नामपदमस्ति। भूतकालः अस्ति किन्तु तस्य शब्दः विभक्ति भवति। नामपदम् इति किमर्थं वदामि, तस्य विभक्तिरूपाणि भवन्ति, किन्तु तद् सरलप्रयोगः अस्ति इति। संस्कृतभारत्याः सृष्टिः न, पाणिनेः सृष्टिः अस्ति। कथं तादृशरूपाणि सिद्ध्यन्ति इति चेत् कृत् इति प्रत्ययः अस्ति, तद् योजयति एतादृशरूपाणि सिद्ध्यन्ति। गतवान् गतवती, गत्वा गन्तुम्, आगत्य इति रूपाणि सन्ति किल। एतत् सर्वं कृत् प्रत्ययस्य योजनेन सिद्ध्यन्ति, रूपाणि सिद्ध्यन्ति। अतः एतस्य कृत् अस्ति किल, तद् कुत्र योजयामः, अन्तिमे योजयामः। अतः कृदन्तप्रत्ययाः इति वदामः। कृदन्तम् इति चेत् कृत् अन्तिमे योजयामः, अतः कृदन्तम्। सुप्पु कुत्र योजयामः, अन्ते योजयामः, अतः सुप्पु अन्ते अस्ति, अतः सुबन्तप्रत्ययः। तिङ् कुत्र योजयामः, अन्ते योजयामः, अतः तस्य नाम तिङ् अन्त, तिङन्त प्रत्ययाः। सुबन्त प्रत्ययाः, तिङन्त प्रत्ययाः, कृदन्त प्रत्ययाः इति त्रयं दृष्टवन्तः। इदानीं प्रधानतया सुप्पु तिङ्, इदानीं कृत् इति एकः प्रत्ययः अस्ति। एवम् इतोपि एकमस्ति तद्धित इति। तद्धित प्रत्ययाः इति। तद्धित प्रत्ययाः, सुप्रत्ययः, तिङ् प्रत्ययः, कृत् प्रत्ययः, तद्धित प्रत्ययः इति। इदानीं तद्धित प्रत्ययः अस्ति किल, तद् किमर्थम्, अस्माकं हितार्थमेव। तत् हितं, तत् जानाति, भाषाप्रयोगे हितं भवति, तत् हितमेव तद्धितम् इति भवति। अतः अत्र तद्धिते सः किं करोति, कृदन्ते धातु एव मूलम् अस्ति, तत्र कृत् योजयति, धात्वर्थः भवति। गतवान् गतवती इति क्रियायाः अर्थः भवति, किन्तु यदा तद्धितं योजयति तत्र कुत्र योजयति इति चेत् नामपदेन एव योजयति। नामपदम् आधारं भवति, नामपद आधारेण तद्धितं योजयति, भिन्न भिन्न अर्थाः आगच्छन्ति, अतः तदेव तद्धित। तद्धित इति प्रत्ययः अस्ति किल, तेन कारणेन एव नूतन नूतन शब्दानाम्, आधुनिक शब्दानां सृष्टिं वयं कर्तुं शक्नुमः। नूतन शब्दानां सृष्टिः कथं, तदर्थं मार्गदर्शनं कृतवान् अस्ति, तदर्थमेव अस्ति तद्धित प्रत्ययः इति। प्रत्ययः नाम तत्र एकैकं किं किं योजनीयम्। इदानीं गतवान्, वान् योजयतु, गतवती, वती योजयतु। किमर्थं वान् वती, वान् इति चेत् पुल्लिङ्गं भवति, वती इति चेत् स्त्रीलिङ्गं भवति, एवमस्ति किल। किन्तु तस्य मूलशब्दः गतवत् शब्दः। पुल्लिङ्गे भवति गतवान्, गतवन्तौ, गतवन्तः। स्त्रीलिङ्गे भवति गतवती, गतवत्यौ, गतवत्यः, एवं। नपुंसकलिङ्गे गतवत्, गतवती, गतवन्ति इति भवति किल।
एवं सः वत् तस्य नाम वत् इति वत् योजयति चेत् एवं रूपं गतवत् इति मूलरूपं भवति, प्रातिपदिकरूपं भवति। पुल्लिङ्गे कथं, स्त्रीलिङ्गे कथं, नपुंसकलिङ्गे कथम् इति सः प्रदर्शयति। एवमेव अत्र तद्धितमस्ति किल, तत्र विभिन्न अर्थेषु एक नामपदमस्ति, तस्य भिन्न अर्थं वयं प्राप्तुम् एतत् योजनीयम् इति सः वदति। इदानीं सन्यासी इति वदामः किल, सन्यासी किल, सन्यासी इति चेत् कः अर्थः? तद् तस्य प्रातिपदिकं किमस्ति? सन्यासिन् इति अस्ति। यदा यः सन्यासं करोति सः सन्यासी। तत् किम् अस्माकं शरीरे यत् मनः अस्ति, अन्य इन्द्रियाणि सन्ति, सर्व इन्द्रियाणां निग्रहणं करोति, सः एव सन्यास, तस्य कार्यस्य नाम सन्यासम् इति। यः तद् करोति सः सन्यासी इति वदामः। गुणः इति वदामः किल, गुणः, यस्य गुणः अस्ति सः गुणी, गुणी इति वदामः। मन्त्री इति वदामः किल। एतत् सर्वं कथम् आगच्छति? गुण इति नामपदमस्ति किल, यस्य गुणः अस्ति सः गुणी, यस्य गुणः अस्ति सः गुणी। यस्य सन्यासगुणः, सन्यासं यः करोति सः सन्यासी। यः मंत्र आलोचनां करोति सः मन्त्री। तन्त्री इति केरळे वदन्ति किल, अय्यप्प मन्दिरे सर्वं तन्त्री नाम तन्त्रशास्त्रं करोति सः, तन्त्रशास्त्रप्रयोगं करोति, अतः तन्त्री। एवम् अतः सः किं वदति? तद् युक्तः इति वक्तुम् इन् इति योजयतु। गुण इन् इति योजयति, गुणिन् इति भवति। गुण इन् इति यदा योजयति इन्, इन् इति प्रत्याहारः अस्ति, प्रत्ययः अस्ति, इन् प्रत्ययः। तद् कुत्र आगच्छति? तद्धित, तद्धितम् इति ब्राड् टापिक् अस्ति, ब्राड् हेडिङ्ग्। तद्धित प्रत्ययः इति एक ब्राड् टापिक् अस्ति, तत्र इन् प्रत्ययः एक सब डिविजन्, तस्य अन्तर्गतः भागः अस्ति। इन् प्रत्ययं योजयतु कस्मिन् अर्थे इति चेत्, यद् पदेन येन पदेन भवान् योजयति तद् सहितः, तद् युक्तः इति अर्थः। तद् युक्तः, गुणयुक्तः, गुणिन्, गुण इन् गुणिन् नाम गुणसहितः, गुणयुक्तः इत्यर्थः। बली, महाबली सर्वं वदामः किल, बली इति चेत् कः अर्थः? बलम् इति अस्ति, बलयुक्तः, बल इन् बलिन् प्रातिपदिकमस्ति, तस्य यदा विभक्तिरूपम् आगच्छति तदा सुप्पु योजनीयम्। योगी, योग अनन्तरम् इन् योजयति, योगिन्। भोगी, पोङ्गल् आगच्छति भोगी इति वदति, भोगी, भोग इन् भोगिन्, रोग इन् रोगिन्। एवं इन् प्रत्ययं योजयति, कः अर्थः भवति? इन् प्रत्यय पूर्वं यद् पदं योजयति तद् युक्तः, तत् सहितः इत्यर्थः। एवं गुणसहितः अस्ति, गुणयुक्तः अस्ति गुणी, बलयुक्तः अस्ति बली।
अतः इन् इति एकः प्रत्ययः कुत्र आगच्छति? तद्धिते आगच्छति। तद्धितप्रत्ययः किन्तु तत्र स्पष्टं सः तद्धितमिति बृहत् विशाल विषयः तत्र एकम् एकम् अंशं वदति तत्र एकः अंशः एव इन् प्रत्ययः इति। इन् इति प्रत्ययः समान अर्थे अन्य एक प्रत्ययं वदति सः समान अर्थः एव बलवान् इति वदामः किल बली इति दृष्टवन्तः कथं बली इति आगच्छति बल इन् बल अनन्तरम् इन् योजयति बली इति आगच्छति इदानीं बलवान् इति चेत् तत्र वत् इति योजयति बलवत् इति चेत् बल समान अर्थः एव समान अर्थः एव किन्तु प्रत्ययः भिन्नः अस्ति प्रत्ययः भिन्नः अस्ति कारणम् अधिक आप्शन् ददाति अधिक आप्शन्स् संस्कृते अस्ति इदानीं भूतकालनिमित्तं पश्यति चेत् भिन्न भिन्न आप्शन्स् सन्ति एकं तु लकारदृष्ट्या भूतकालः अस्ति कृदन्तदृष्ट्या भूतकालः अस्ति इतोपि सरलं कर्तुं स्म योजयति चेत् भूतकालार्थः भवति गच्छति गच्छति स्म इति भूतकालार्थः एवं बहुविध आप्शन्स् विकल्पाः सन्ति तदा एव भाषायाः विकासः अधिकः भवति तदर्थम् अर्थः समानः एव किन्तु अन्ये किमस्ति इति चेत् अन्यप्रत्ययं योजयतु इति इन् इति यदा प्रत्ययमस्ति गुण इन् नाम गुणयुक्तः गुणवान् गुणवान् अर्थः समानः एव किन्तु प्रत्ययः भिन्नः तदपि तद्धितप्रत्ययः वान् इति कुत्रचित् किं भवति मान् इति भवति शक्ति मान् बुद्धिमान् किल बुद्धिमान् मान् तत्र वान् एव अनन्तरं तद् यदा इदानीं बलवान् शक्तिमान् कुत्र मान् अस्ति कुत्र वान् अस्ति वान् पूर्वं किमस्ति अकारान्तः अस्ति यत्र अकारान्तः नास्ति तत्र मान् अकारान्तः अस्ति चेत् वान् अन्यत्र मान् एतद् जानीमः मान् इव वयं सन्तोषेण तुल्लि तुल्लि गच्छामः वान् मान् गतवान् शक्तिमान् बुद्धिमान् दयावान् अकारान्तः किल अतः दयावान् कृपावान् भगवान् भगवान् किल एवं समानार्थः एव तद्युक्तः तदर्थम् अन्य प्रत्ययं वदति यद्यपि अर्थः समानः किन्तु अन्यः प्रत्ययः अस्ति वान् मान् इति प्रत्ययः अस्ति अन्य समान अर्थे अस्ति लुः इति भवति कृपालुः क्रीडालुः इति वदामः किल अर्थः कः तद् तत्र सामर्थ्यमस्ति तद् युक्तः कृपायुक्तः भगवान् कृपालुः अस्ति इति वदामः कृपालुः दयालुः अस्ति दयालुः अस्ति यः क्रीडति सः क्रीडालुः अस्ति इति वदामः लुः तद्धितलुः तद्धितलघु अस्ति एवं अर्थः समानः एव किन्तु भिन्न भिन्न प्रत्यययोजनेन सः प्रतिपादयति रूपाणि भिन्नानि भवन्ति एकत्र गुणी इति वदामः अन्यत्र गुणवान् इति वदामः गुणालुः इति वदामः
अतः भिन्न भिन्न रूपाणि भवन्ति, अर्थः समानः, अर्थः समानः भवति, एवम् एकमस्ति। अनन्तरं तद्धिते अपत्याधिकारः इति एकः चाप्टर् अस्ति, एकः विषयः अस्ति। अपत्यम् इति वदामः किल, चैल्ड् इति वदामः, कुळन्दै इति तमिळ् भाषायां वदामः। तदा स्त्री वा पुरुषः वा इति कथं जानीमः? तर्हि एकपदं योजनीयं, मेल् चैल्ड्, फीमेल् चैल्ड्, आन् कुळन्दै, पेन् कुळन्दै इति योजयामः किल। एवमेव संस्कृते अपत्यम् इति चेत् पुरुषः वा स्त्री वा इति न जानीमः, अतः पुमान् इति योजयति पुरुषः, स्त्री इति योजयति चेत् महिला इति अपत्यं पुमान्, अपत्यं स्त्री इति द्विविधं वदति। अपत्यं पुमान्, अपत्यं स्त्री। इदानीं कस्य अपत्यम् इति प्रश्नः भवति किल, कस्य अपत्यं? तदा तत्र समासः, समासदृष्ट्या किं भवति? षष्ठी विभक्ति भवति, षष्ठी विभक्ति। पर्वतः अस्ति, नाम पर्वतः महाराजः अस्ति, तस्य अपत्यम् अस्ति स्त्री पार्वती। पर्वतस्य अपत्यं स्त्री पार्वती, पर्वतस्य अपत्यं स्त्री। अत्र पर्वत इति यदा प्रासेसिंग कुर्मः पार्वती इति भवति। कथम् इति चेत् तद्धितकारणेन, तद्धितस्य अपत्याधिकारः इति अपत्य विषये वदति तद्धित प्रत्ययः, अतः अपत्य विषये यत् यत् आगच्छति तत्सर्वं तद्धित प्रत्यय अंतर्गतः। पर्वतस्य अपत्यं स्त्री पार्वती इति वदामः। रामः अस्ति, कस्य पुत्रः? दशरथस्य पुत्रः अस्ति। दशरथस्य अपत्यं पुत्रः इति कारणेन पुमान्, तत्र किं भवति? दाशरथिः इति भवति। तत्र पर्वत पार्वती इति परिवर्तनं, दशरथ दाशरथि इति परिवर्तनमस्ति किल। तद् तद्धित प्रयोगेन किं भवति? एवं परिवर्तनं भवति। दशरथः, दशरथस्य अपत्यं पुमान् दाशरथिः। दाशरथि इति पदं कथं सिद्ध्यति? तादृशरूपं कथं सिद्ध्यति? तद्धित कारणेन। तत्र सः वदति पूर्वं यदस्ति तद् दीर्घं भवति, दशरथ दाश, अनन्तरं विकारान्तम् आगच्छति, एवं तस्य एकः क्रमः अस्ति, एकः क्रमः अस्ति। अतः तद् तद्धित सम्बन्धः अस्ति। तत् प्रासेसिंग कथं कुर्मः? तद्धित अनुसृत्य कुर्मः। अतः अपत्याधिकारं यत् यत् अस्ति तत्सर्वं तद्धित अंतर्गतः भवति, तद्धित अंतर्गतः भवति। तत्र साक्षात् पुत्रः भवति, अतः परम्परायाम् आगतः इति भवति, परम्परायाम् आगतः। इदानीं दाशरथिः इति वदामः, रामः इति वदामः। रामः एव दाशरथिः वा? लक्ष्मणः अपि दाशरथिः, दशरथस्य अपत्यं। भरतः अपि दाशरथिः एव, शत्रुघ्नः अपि दाशरथिः एव। किन्तु रूढी इति एकम् अस्ति, कन्वेन्शनल् इति वदामः किल। यद्यपि दाशरथिः इति चेत् रामः, लक्ष्मणः, भरतः, शत्रुघ्नः अस्ति, किन्तु व्यवहारे
वयं यथा दाशरथिः इति अस्ति रामः इत्येव अर्थं वयं स्वीकुर्मः। एतत् कन्वेन्शनल् अस्ति, एतत् अस्माकं व्यवहारदृष्ट्या अस्ति। एतत् अपत्यं साक्षात् पुत्रः अस्ति। रामस्य अन्य एक नाम अस्ति राघवः इति वदामः, राघवः इति वदामः। तत्र रघुः रघुशब्दः अस्ति, तस्य षष्ठी किं रघोः गुरोः इव, गुरोः एव रघोः अपत्यं पुमान् वासः न। तस्मिन् परम्परायां रघुपरम्परा तस्य परम्परायाम् आगतः। परम्परा इति वक्तुं गोत्र इति वदन्ति, गोत्रशब्दस्य प्रयोगं करोति। रघोः गोत्र अपत्यं पुमान्, गोत्रापत्यं पुमान्। गोत्र अपत्यं सन्धिः अस्ति, कः सन्धिः? सवर्ण दीर्घ संधिः। गोत्रापत्यं पुमान् राघवः। अतः द्विविधं भवति, साक्षात् पुत्रः अस्ति, तत्र अपत्यं पुमान् इति वदामः। यदि परम्परायां वंशावली मध्ये आगच्छति इति सूचयितुं किं कुर्मः? गोत्रापत्यं पुमान्, गोत्रापत्यं स्त्री, अपत्यं स्त्री, अपत्यं पुमान्, गोत्रापत्यं पुमान्, गोत्रापत्यं स्त्री इत्यादिकम् आगच्छति। तस्य रूपसिद्धिः केन कारणेन? रूपे परिवर्तनमस्ति किल, रघु एव अस्ति राघवः इति आगच्छति, दशरथ इत्येव अस्ति दाशरथिः इति आगच्छति, पर्वत इत्येव अस्ति पार्वती इति आगच्छति। तत्सर्वं न न राघवः इति चेत् लक्ष्मणः अपि एव। आम् आम्, तत्र किम् इति चेत् तदेव रूढी इति वदामः किल, रूढी। कारणं किम् इति चेत् तदा एव स्पष्टता भवति अथवा कष्टता भवति, अर्थ अवगमनं। यदा एकः श्लोकः अस्ति, रामस्य विषये अस्ति वा, लक्ष्मणस्य विषये अस्ति वा, दशरथस्य विषये अस्ति वा इति वयं कथं जानीमः? अतः एव एकः नियमम् उक्तवन्तः, एतस्य पदस्य अस्ति चेत् एषः अर्थः स्वीकरणीयः इति। पंकजम् इति पदमस्ति किल, कः? कमलं। किमर्थं कमलं? तस्य वास्तविक लिटरल सेन्स् पश्यते, पंकात् जायते इति। पंकात् यत् यत् जायते तत्सर्वं पङ्कजमेव। किन्तु अर्थ अवगमनार्थम् अर्थस्पष्टनिमित्तं ते किं कृतवन्तः? पंकजं, यद्यपि पंकजात् भिन्न भिन्न वस्तूनि आगच्छन्ति, तथापि कमलम् इत्येव स्वीकरणीयं। तदेव कन्वेन्शन्। नो चेत् कन्फ्यूषन् एव भवति। कन्वेन्शन् नास्ति चेत् तत्र कन्फ्यूषन् भवति। तदर्थमेव तदेव रूढी इति उक्तवन्तः। अतः राघवः इति यदा वदामः, दशरथः अपि राघवः भवति, लक्ष्मणः अपि राघवः भवति, शत्रुघ्नः अपि राघवः भवति। किन्तु रूढी दृष्ट्या किं कुर्मः इति चेत् रामः इत्येव वयं स्वीकुर्मः। अतः रघोः गोत्रापत्यं पुमान् इति वदामः, दशरथस्य अपत्यं पुमान् इति वदामः, पर्वतस्य अपत्यं स्त्री पार्वती इति। एवं तद्धित प्रत्यये अपत्य विषये यद् वदति तदपि तद्धित सम्बन्धः एव। बहूनि उदाहरणानि भवतः पुस्तके अस्ति। केवलं कथं तस्य तात्पर्यं किं, कथम् आगच्छति इति अहं सूचयामि। आम्, कारणम् इदानीं गणितशास्त्रे अपि
किं भवति इति चेत् यदा प्रासेसिङ्ग् करोति तस्य भेदः भवति किल। अतः सः एवमस्ति। इदानीं वसुदेवः पुत्रः अस्ति, वसुदेवस्य पुत्रः वासुदेवः इति भवति किल। दशरथस्य यदा भवति तत्र अन्ये लघु प्रासेसिङ्ग् भवति, तत् सूत्रे वदति एवं भवति चेत् दशरथपदमस्ति चेत् एवं भवति इति। तत् प्रासेसिङ्ग् यदा तद्धितं योजयति, प्रासेसिङ्ग् यदा करोति तत्र भेदः भवति। तद् किञ्चित् अग्रे पश्यामः। केवलं दशरथ अस्ति चेत् दाशरथिः इति स्वीकरोति, तत्र प्रासेसिङ्ग् मध्ये भेदः अस्ति। अतः तद्धिते अपत्यविषये यदागच्छति तद् अपत्यविषये यदागच्छति तदपि तद्धितसम्बन्धः, तद्धितप्रत्ययसम्बन्धः इति स्वीकुर्मः। अनन्तरं अद्य प्रातस्मरणे यं वैदिक इति उक्तवन्तः किल। वैदिक इति एकः शब्दः आगतः। वैष्णव, शैव इत्यादिकम् आगच्छति किल। कथं वैदिक वेदसम्बन्धः अस्ति किल। वैदिकः इति वदामः। यं वैदिका मन्त्रदृशः पुराणाः इति आगच्छति। वैदिकाः इति आगच्छति किल। वेदसम्बन्धः अस्ति। सम्बन्धं यदा सम्बन्धार्थः भवति तत्र तद्धित सूचयति, तत्र कथं परिवर्तनं करणीयं। वेदसम्बन्धः अस्ति वैदिक, वै इति भवति। शिवसम्बन्धः अस्ति शैव, विष्णुसम्बन्धः अस्ति वैष्णव। यं वैष्णवा विष्णुरिति स्तुवन्ति इति आगच्छति किल। एवं तत् तस्य सम्बन्धः अर्थः यदा भवति तत्र परिवर्तनं भवति, तद्धित दृष्ट्या परिवर्तनं भवति। तदपि तद्धितप्रत्ययस्य अन्तर्गतः विषयः अस्ति। वैष्णवः, शैवः, वैदिकः एतत् सर्वम् अन्तर्गतः, तद्धित अन्तर्गतः विषयः। यदा एकः कार्यक्रमः अस्ति, अन्तिमे एकं गीतं गायामः किल, जनगण इति। तस्य गीतस्य नाम किं? देशीयगीतं वा देशीयगीतं वा? देशीय, देशीय न देशीयगीतं। ईय ईयो पत्ता वच्चिरुक्को। किमर्थम् इति चेत् सम्बन्धः इत्यर्थः। तत् सम्बन्धः देशसम्बन्धगीतं, तद् देशीयगीतम् इति चेत् देशसम्बन्धगीतं। देशीयगीतं, देशस्य इदं देशीयं, देशस्य इदं। तत्र किं भवति? अयम् इयम् इदम् इति। गीतम् इति लिङ्गं किं? नपुंसकलिङ्गम्। अतः इदं देशस्य इदं देशीयं गीतं। भक्तः, भक्तः तर्हि किं लिङ्गं? पुल्लिङ्गम्। अतः अयं भक्तः देशीय भक्तः, देशभक्तः इत्यादिकं वदामः किल। देशस्य नाम देशीयभक्तः नाम देशसम्बन्धभक्तः, देशीय, देशीया तदा इयम् इति। अतः अयम् इयम् इदं पुल्लिङ्गसम्बन्धः अस्ति चेत् अयम् इति योजनीयं, देशस्य अयम् इति। यदि स्त्रीलिङ्गसम्बन्धः अस्ति पदस्य तदा देशस्य इयम् इति योजनीयं। यदि नपुंसकलिङ्गस्य सम्बन्धः अस्ति तदा देशस्य इदम्। अत्र अयम् इयम् इदं किं सूचयति? सम्बन्धं सूचयति,
देशस्य सम्बन्धः अस्ति, देशस्य सम्बन्धः अस्ति इय, अतः देश इय देशीयगीतं। तत्र राष्ट्र अस्ति किल, राष्ट्रिय, तत्र एव कुत्रचित् सर्वथा यदा नियमः अस्ति तस्य किं भवति, विकल्पः अपि भवति किल, अन्य एक्सेप्शन् वदामः किल, एक्सेप्शनल् केसस् अपि भवन्ति। अतः राष्ट्रियगीतं, राष्ट्रीय नास्ति, राष्ट्रीय न राष्ट्रिय, तत्र एकम्, अन्यत्र सर्वत्र दीर्घमेव भवति। भारतीय विद्याभवन् इति अस्ति किल, किमर्थं भारतीय इति अस्ति, इय योजयति चेत् भारतसम्बन्ध इत्यर्थः, भारतसम्बन्धः, तदा भारतस्य भारतीय, भारतीयम् इति चेत् भारतस्य इदं भारतीयं, भवनम् इति नपुंसकलिङ्गं किल, अतः भारतीयं भवनं, भारतसम्बन्धभवनम् अस्ति इति। अतः सम्बन्ध अर्थे वयं तद्धित प्रत्यय प्रकारेण पदनिर्माणं कुर्मः। अन्य एकमस्ति भाव अर्थः इति। भावः तद् यत्र अस्ति तत् इति। आङ्ग्लभाषायामपि किं कुर्मः, नेस् इति वदामः किल, क्लेवर्नेस् इति वदामः। एवं तद् अस्ति, तद् नेस् इति किं सूचयति, तद् अस्ति इत्यर्थः, तत् गुणः अस्ति। एवं वक्तुं तद्धितप्रयोगः अस्ति, तत्र किं भवति इति चेत् त्वम् अथवा ता इति योजयामः। त्वं ता अर्थः समानः, भावार्थे एव। इदानीं घटः अस्ति इति वदामः। घटः नाम यत्र घटत्वम् अस्ति तदेव घटः भवति। घटः इति वदामः, कदा घटः इति वदामः, तत्र घटत्वम् अस्ति तदा घटः। भवान् मनुष्यः एव नास्ति इति तर्जनं कुर्वन्ति, किमर्थं, कारणं मनुष्यस्य गुणः यः अस्ति तत् तस्य समीपे नास्ति, अतः मनुष्यत्वं नास्ति इति वदामः किल। मृगत्वमस्ति मनुष्यत्वं नास्ति इति वदन्ति। भवतः व्यवहारः मृगः इव अस्ति, भवतः गुणः मृगत्वगुणः। भवतः व्यवहारः उत्तमः अस्ति, मनुष्यत्वं भवतः अस्ति, भवति अस्ति, अतः तत्र त्वम् इति योजयामः। एवमेव ता इत्यपि योजयितुं शक्नुमः। मनुष्यता, घटता, पटता, पटं नाम क्लॉथ, एवं घटता पटता सर्वं, ता अर्थः समानः एव, त्वम् अथवा ता, त्वम् अथवा ता। एतद् किं, तद् भावम् अस्ति, घटस्य भावः अस्ति। घटः कथं भवेत्, तस्य स्वभावः कथं भवेत्, सः स्वभावः घटे अस्ति, अतः घटत्वम् अस्ति इति वदामः। मनुष्यस्य स्वभावः यद् अस्ति तद् अस्ति, तदा मनुष्यत्वम् अस्ति। मृगस्य स्वभावः अस्ति, तदा मृगत्वम् अस्ति। वानरस्य स्वभावः अस्ति, तर्हि वानरत्वम् अस्ति। जड स्वभावः अस्ति, जडत्वम् अस्ति इति वदामः। त्वम् इति यदा योजयति तत् किं भवति, तत् स्वभावम् अस्ति इति। तदेव जडता इति वदन्ति। जड
जडता इति नाम जडत्वम् अस्ति जडत्वम् अस्ति अतः तस्य भावः जटस्य भावः जटत्वं जटस्य भावः जटता इति तत्र भावः इति पदं तत्र योजयामः गुणस्य भावः गुणत्वं दृढस्य भावः दृढता कोमलत्वं कोमलता सरलत्वं सरलता कठिनत्वं कठिनता कठिनस्य भावः इति क्रूरत्वं क्रोधत्वम् एवं त्वम् अथवा ता इति योजयामः तदा महत्त्वं महतः भावः महत्त्वं विद्या विद्यात्वं एवं कोमलत्वं कोमलस्य भावः कोमलत्वम् अस्ति समत्वं योग उच्यते किल भगवद्गीता समत्वं समत्वं समता अतः त्वम् अथवा ता इति भावार्थे वयं योजयामः यदा पदस्य विभजनं कुर्मः विग्रहवाक्येन वदामः तत्र किं भवति षष्ठी अनन्तरं त्वं भावः इति वदामः किन्तु रूपं कथं भवति कोमलस्य भावः कोमलत्वं कोमलस्य भावः कोमलता एवं भवति पंडितस्य त्यं त्यं इदानीं ता इति अस्ति किल अन्य अर्थे अपि ता आगच्छति समूहार्थे ता भवति समूहः समूहः समुदायः इति वदामः किल समुदायः समूहः समूहार्थ सूचनार्थं ता इति योजयामः जनसमुदायः अस्ति जनता जनता पार्टी इति वदन्ति किल जनसमूहः इत्यर्थः ममता मम समूहः पूर्वं सामान्यजनानां निमित्तं न्यूनमूल्येन भोजनमासीत् तस्य नाम जनता सापाड् नाम जनसमूहस्य सामान्यजनसमूहस्य इति अर्थे तत्र ता इति योजयामः ता इति योजयति चेत् कः अर्थः भवति समुदायः इत्यर्थः समुदायार्थे भवति अतः तत्रापि ता अस्ति अत्रापि ता अस्ति कथं वयं जानीमः सान्दर्भिकः अर्थः कः इति एतादृशप्रयोगः सर्वासु भाषासु अस्त्येव रेड् इति वदति किं स्पेल्लिङ्ग् लिखामि इति चिन्तयति वा सन्दर्भः कः वर्णविषये वदति वा क्रियाविषये वदति वा इति वर्णविषये चेत् स्पेल्लिङ्ग् भिन्नं क्रियाविषये वदति चेत् रीड् रेड् रीड् रेड् रेड् अस्ति किल स्पेल्लिङ्ग् किम् एतद् वर्तमानकालः वा भूतकालः वा कथं सन्दर्भः एव तस्य निश्चयं करोति सान्दर्भिकः अर्थः अस्ति सन्दर्भम् अनुसृत्य वयं निश्चयं कुर्मः किल एवमेव ता इति योजयति समूहार्थः वा भावार्थः वा इति वयं सान्दर्भिकम् अर्थं स्वीकृत्य शक्नुमः
सन्दर्भः एव नास्ति किं करोमि द्वयमपि लिखतु दोषः नास्ति अथवा यत्किमपि लिखतु दोषः नास्ति कारणम् अहम् एवं सन्दर्भं चिन्तितवान् अतः एवमस्ति अतः यदि स्पष्टता आवश्यकी सन्दर्भः आवश्यकः भवति सन्दर्भम् अनुसृत्य ताप्रयोगेण तत् समूहार्थः वा अथवा भावार्थः वा इति निश्चयः भवति ता इति अन्यः एकः विषयः अस्ति चायं पातुं किम् आवश्यकं बृहत् अस्ति वा लघु अस्ति वा लघु एव अस्ति चषकः यदि गृहतः आगच्छति तद् बृहत् चषकः भवति यदा अत्र यच्छन्ति तदा कप् स्माल् एव भवति कारणं किं वयं पाणिनीमार्गम् अनुसरामः अल्पार्थे कप् इति उक्तवान् अस्ति अल्प अर्थे अल्पं नाम किञ्चित् इत्यर्थः लघु इत्यर्थः अतः कप् किमर्थमस्ति अल्प अर्थे अस्ति नाम कप् इति प्रत्ययः अत्र किं भवति क इति भवति पदेन क इति यदा योजयति तदा अल्प अर्थं नाम लघु इति अर्थं बोधयति सामान्यं वयं व्यवहरामः किल बालः इति अस्ति वयं किं वदामः बालकः इति वदामः बालः बालकः इति कः अर्थः बाल सामान्यम् अस्माकं दृष्ट्या व्यवहारस्य दृष्ट्या बालः बालकः समानः एव किन्तु सूक्ष्मभेदः अस्ति सामान्यं तमिळ् मध्येपि व्यवहारमस्ति पय्यन् इति वदामः चिन्न पय्यन् इति वदामः किल पय्यन् इति वदामः चिन्न पय्यन् इति वदामः तत्र सूक्ष्मतया अर्थभेदः अस्त्येव एवमेव बालः इतोपि लघु अस्ति चेत् सः बालकः कारणं किं कप् योजितवन्तः अल्पत्वं सूचयति सः बालस्य अपेक्षया इतोपि न्यूनवयस्कः अस्ति इति सूचयितुं बालकः इति वदामः वृक्षः अस्ति बृहत् अस्ति लघु अस्ति चेत् वृक्षकः वृक्षः नाम ट्री भवति सामान्य चेडी इति चेत् वृक्षकः कः तत्र योजयति चेत् यत् बृहत् अस्ति तस्य अल्पत्वं बोधयति सूचयति बालः बालकः वृक्षः वृक्षकः इति तदेव ह्यः अहम् उक्तवान् किल आटिकनालिकात् एवमेव सर्वत्र इति नास्ति यत्र साध्यता अस्ति तद् अतः कप् इति एकः प्रत्ययः अस्ति इतः परं यदा यदा चायकप् पश्यति पाणिनीं स्मरामः अनन्तरं तरतम इति वदामः तरतम एतत् किं भवति यदा एक वस्तु अस्ति तस्य विषये तद् अन्यवस्तुना सह यदा वयं तोलनं कुर्मः तदा किं भवति इति चेत् तरतम इति आगच्छति इदानीम् एकः बालकः अस्ति उन्नतः बालकः इति वदामः उन्नतः बालकः इति अन्यः एकः बालकः आगच्छति तस्य अपेक्षया सः कथमस्ति उन्नततरः अस्ति एकः वर्गः अस्ति
तरः उन्नततरः एक वर्गः अस्ति यदा वर्गे पश्यामः सः एव अत्यन्त उन्नतः बालकः अस्ति अन्ये सर्वे वामनाः एव तस्य अपेक्षया तदा उन्नततमः तमिळ् भाषायां तरं वदन्ति किल कुतः संस्कृततः तरम् उयर्तरम् इति वदन्ति निरन्तरम् अतः अत्र तर इति चेत् अन्य अपेक्षया अधिकं न्यूनम् इत्यादिकं यदा वयं कंपैरिजन् कुर्मः तत्र आङ्ग्लभाषायां पॉजिटिव डिग्रीस् ऑफ कंपैरिजन् इति वदन्ति किल तत्र सामान्यस्य पॉजिटिव डिग्री इति वदन्ति किञ्चित् इतोपि अन्येन सह यदा तोलनं करोति कंपेर् करोति कंपैरेटिव डिग्री इति वदन्ति तदेव इति यदा स्पष्टं निर्देशं करोति तदा सुपर्लेटिव इति वदन्ति किल तस्मिन्नेव यदा उन्नतः इति पॉजिटिव अस्ति तदा तर इति योजयति चेत् अन्येन सह तोलनं करोति इति अनन्तरं तदेव उत्कृष्टमस्ति इति सूचयति तदा तरतम इति भवति साधकतमं करणम् इति करणकारकस्य लक्षणं वदति पाणिनि साधकतमम् इति नाम अत्यन्तं साधकं तदेव साधनम् अस्ति इति सूचयितुं तत्र तमप्रत्ययस्य प्रयोगं करोति तम इति चेत् तदेव उत्कृष्टम् इति अतः तरतम अस्तु इदानीं पुल्लिङ्गे अस्ति स्त्रीलिङ्गं चेत् उन्नता उन्नततर स्त्रीलिङ्गे भवेत् अनन्तरम् उन्नततमा उन्नततरा उन्नततमा नपुंसकलिङ्गे चेत् उन्नतम् उन्नततरम् उन्नततमम् एतत् सर्वं संस्कृते विशेषणपदम् इति वदामः अड्जेक्टिव् इति वदन्ति किल आङ्ग्लभाषायां तद् विशेषणपदम् इति वदामः तमिळ् मध्ये किं विशेषणपदस्य अडैमொழி तर्हि तोसैमொழி अस्ति वा इति मा पृच्छतु अतः अत्र तस्मिन् विषये वदामः विशेषं यद्यत् पदं विशेषणपदम् अस्ति तस्य लिङ्गत्रयमपि भवति विशेषणपदं यदस्ति तस्य किं भवति लिङ्गत्रयं भवति उन्नतः उन्नत शब्दः अस्ति किल विशेषणशब्दः अस्ति अतः उन्नतः उन्नता उन्नतं तर योजयति तदपि विशेषणमेव भवति अतः उन्नततरः उन्नततरा उन्नततमम् स्त्रीलिङ्गे चेत् उन्नत उन्नता उन्नततरा उन्नततमा नपुंसकलिङ्गे उन्नतम् उन्नततरम् उन्नततमम् अतः विशेषणपदम् इति यदा प्रयोगं कुर्मः तर्हि कः अर्थः लिङ्गत्रयेपि तस्य रूपं भवति इत्यर्थः अतः तरतम यदा योजयति तत्सर्वं विशेषणपदेन भवति अतः लिङ्गत्रयेपि रूपाणि भवन्ति तद् वयं स्मरामः एतावत्पर्यन्तं किं किं दृष्टवन्तः एकवारं परिशीलनं कुर्मः वा प्रत्ययाः कतिविधप्रत्ययाः प्रधानतया सन्ति इति दृष्टवन्तः सुप्रत्ययः तिङ् प्रत्ययः कृत् प्रत्ययः तद्धितप्रत्ययः इति सुप्रत्ययं कुत्र योजयामः नामपदेन नाम नामपदस्य मूलपदमस्ति किल तेन सह वयं योजयामः सुप् योजयति चेत् किं भवति तस्य फलं किं विभक्तिरूपाणि भवन्ति सुप् योजनेन विभक्तिरूपाणि भवन्ति अस्तु तिङ् प्रत्ययं कुत्र योजयामः
क्रियापदस्य मूलपदेन तस्य नाम किं धातुः इति धातुना सह तिङ् योजयामः एवं तिङ् योजनेन किं फलं भवति क्रियारूपाणि किम् इति वदामः तस्य लकाराः लकाररूपाणि भवन्ति उत्तमम् अनन्तरं कृत् प्रत्ययं कुत्र योजयामः न न धातुना सह योजयामः कृत् प्रत्यययोजनेन धात्वर्थः भवति किन्तु तस्य रूपाणि नामपदरूपाणि भवन्ति कुत्रचित् अव्ययमपि भवति गन्तुम् अव्ययं पदं गत्वा अव्ययम् आगत्य अव्ययं भवति नामपदं भवति कदाचित् रूपाणि भवन्ति कदाचित् अव्ययं भवति नाम अव्ययं नाम तस्य अन्यरूपाणि न भवन्ति एकमेव रूपं गन्तुम् इति चेत् एकमेव रूपं भवति अस्तु एवं कृदन्तस्य तद्धितम् इदानीं तद्धितः तद्धितप्रत्ययः कुत्र कुत्र आगच्छति एकं तु अपत्याधिकारः अपत्यविषये यदा वदति तत्र तद्धितप्रयोगः अस्ति उदाहरणानि कानि पर्वतस्य अपत्यं स्त्री पार्वती वसुदेवस्य अपत्यं पुमान् वासुदेवः किन्तु तत्र रूपभेदः पाणिनि अन्य सूत्र द्वारा कुत्र भेदः भवति इति दशरथस्य अपत्यं पुमान् दाशरथः नास्ति दाशरथिः नो चेत् दाशरथः इति भवति किन्तु दाशरथिः कारणं व्याकरणशास्त्रम् अनन्तरं भाषा न पूर्वं भाषा अस्ति व्याकरणशास्त्रं किं करोति इति चेत् दृढं करोति एवमेव वक्तव्यं तदर्थं सः किं करोति रूल् योजयति अतः दशरथस्य अपत्यं पुमान् दाशरथिः अनन्तरं साक्षात् पुत्रः चेत् अपत्यम् इति वदामः परम्परायाम् आगतः इति चेत् गोत्रापत्यम् इति वदामः रघोः गोत्रापत्यं पुमान् राघवः एवं अपत्याधिकारः इति तद्धित अन्तर्गतः विषयः अनन्तरम् इन् प्रत्ययं योजयामः कुत्र योजयामः तद् युक्तः तत् सहितः इति गुणम् अस्य अस्ति इति गुणी अस्य गुणम् अस्ति अतः गुणी समानार्थे अन्य एक प्रत्ययं योजयामः तदा किं भवति वान् वान् मध्ये एव किं भवति अन्य एक आप्शन् अस्ति वान् अथवा मान् कुत्र मान् योजयामः आवर्जयित्वा अकारान्तं न आकारान्तं न अन्य अन्तं यदा भवति तत्र किं भवति मान् भवति पुमान् इति वदामः किल पु पुं तदेव पु अनन्तरं मान् आगच्छति कारणम् उ अस्ति अतः अकार अन्तं अथवा आकारान्तं विना अन्य अन्तम् अस्ति चेत् तत्र मान् अकारान्तम् अथवा आकारान्तम् अस्ति चेत् तत्र मान् अर्थः समानः एव इन् प्रत्यययोजनेन यः अर्थः अस्ति समानार्थः किन्तु रूपभेदः भवति अनन्तरं लुः लु यदा योजयामः अर्थः समानः एव तद् युक्तः तत् सहितः इत्यर्थः एवं इन् वान् मान् अनन्तरं लु विषये दृष्टवन्तः अनन्तरं किं दृष्टवन्तः भाव सम्बन्धार्थः भावार्थः इति वैदिकाः शैवाः वैष्णवाः इति वदामः विष्णुसम्बन्धाः भक्ताः सन्ति विष्णुसम्बन्धभक्ताः नाम विष्णुं एव अर्चनां कुर्वन्ति शिवमेव अर्चनां कुर्वन्ति पूजयन्ति अतः शैवाः वैष्णवाः इति वदामः वेदसम्बन्ध वेदपण्डिताः सन्ति वेदज्ञाः सन्ति तदा वैदिकाः इति वदामः जैन जिन सम्बन्धः अतः एव जैन इति वदामः एवं सम्बन्धार्थः
अनन्तरम् ईय इति भारतीय इति वदामः तत्र तत्सम्बन्ध देशीय इति च देशसम्बन्ध इति सम्बन्धार्थे वयं वदामः भावार्थः अस्ति सम्बन्धार्थः अस्ति अनन्तरं त्वं ता इति द्वयमस्ति तत् भावार्थं प्रकटयति तत्र ता इति केवलं भावार्थेन अन्यसन्दर्भे अपि तस्य प्रयोगः अस्ति कः सन्दर्भः समूहार्थे अपि तस्य सम्बन्धः भवति एवं तरतम इति यदा योजयति तत्र यदा तोरण एतद् तोलनदृष्ट्या यदा भवति तत्र तरतम इति प्रयोगः भवति अनन्तरम् अन्तिमे अल्पेन समापितवन्तः किं क इति यदा योजयति तत् लघ्वर्थे भवति तदेव अल्पार्थे कप् எல்லாரும் கப்புன்னு பிடிச்சிட்டு இருப்பீங்கன்னு நினைக்கிறேன். தன்யவாதம்.